श्लोकं 33 चक्रपुरा जीवगणस्य कर्म दोषात् समा 15 क्षमायां वृष्टिं न चक्रे धरणी च शुष्कवापी तडागादि जलाशयासीत् सस्यानि शुष्कानि खगान् मृगांश्च भुक्त्वाप्यतृप्ता क्षुधया तृषा च निपीडिता मर्त्यशवानि चाहो मर्त्या अनिष्टानि अपि भुञ्जते स्म क्षुधार्थिता सर्वजना महापत् विमुक्तिकामा मिलिता कदाचित् तपोधनं गौतममेत्य भक्त्या पृष्टा मुनिं स्वागमहेतुमूचुः विज्ञाय सर्वं मुनिराट् कृपालुः सम्पूज्य गायत्रभिधां शिवे त्वां प्रसाद्य दृष्ट्वा च तवैव हस्ताद् लेभे नवं कामदपात्रमेकम् दुकूलसौवर्णविभूषणवर्णवस्त्रादिगावो महिषादयश्च यद्यज्जनैरीप्सितमाशु तत्पात्रतो देवि समुद्बभूव रोगो न दैन्यं न भयं न चैव जनामितो मोदकरा बभूवुः ते गौतमस्योग्रतपप्रभावम् उच्चैर्जगुस्त्वां करुणार्द्रतां च एवं समाद्वादश तत्र सर्वे निन्युः कदाचिन्मिलितेषु तेषु श्रीनारदो देवी शशीव गायत्री आश्चर्यशक्तिं प्रगृह्णवाप सपूजितस्तत्र निषण्ण उच्चैः निवेद्यतां गौतमकीर्तिलक्ष्मीं सभासु शक्रादिसुरैः प्रगीतां जगामसन्तो जगृषु कृतज्ञाः काले धरां वृष्टिसमृद्धसस्यां दृष्ट्वा जना गौतममानमन्तः आपृच्छ्यते सज्जनसङ्गपूत मुदा जवात् स्वस्वगृहाणि जग्मुः दुःखानि मे सन्तु यतो मनो मे प्रतप्तसङ्घट्टितहेमशोभि विशुद्धमस्तु त्वयि बद्धरागो भवानि ते देवि नमोऽस्तु भूयः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।